अथ दशमः सर्गः। मन्दोदरी दर्शनम्। तत्र दिव्योपमं मुख्यं स्फाटिकं रत्नभूषितम् अवेक्षमाणो हनुमान् ददर्श शयनासनम्। दाक्तकाञ्चनचित्राङ्गैर्वैडूर्यैश्च वरासनैः महार्हास्तरणोपेतैरुपपन्नं महाधनैः। तस्य चैकतमे देशे सोऽग्र्यमाला विभूषितं ददर्श पाण्डुरं छत्रं ताराधिपतिसन्निभम्। जातरूपपरिक्षिप्तं चित्रभानुः समप्रभम् अशोकमाला विततं ददर्श परमासनम्। वालव्यजनहस्ताभिर्वीज्यमानं समन्ततः गन्धैश्च विविधैर्जुष्टं वरधूपेन धूपितम्। परमास्तरणास्तीर्णम् आविकाञ्चिनसंवृतं दामभिर्वरमाल्यानां समन्तादुपशोभितम्। तस्मिञ्जीमूतसङ्काशं प्रदीप्तोत्तमकुण्डलं लोहिताक्षं महाबाहुं महारजतवाससं। लोहितेनानुलिप्ताङ्गं चन्दनेन सुगन्धिना सन्ध्यारक्तम् इवाकाशे तोयदं सतडिद्गणम्। वृतमाभरणैर्दिव्यैः सुरूपं कामरूपिणं सवृक्षवनगुल्माढ्यं प्रसुप्तमिव मन्दरम्। क्रीडित्वोपरतं रात्रौ वराभरणभूषितं प्रियं राक्षसकन्यानां राक्षसानां सुखावहम्। पीत्वाप्युपरतं चापि ददर्श स महाकपिः भास्वरे शयने वीरं प्रसुप्तं राक्षसाधिपम्। निःश्वसन्तं यथा नागं रावणं वानरर्षभः आसाद्य परमोद्विग्नः सोपासर्पत् सुभीतवत्। अथारोहणमासाद्य वेदिकान्तरमाश्रितः सुप्तं राक्षसशार्दूलं प्रेक्षते स्म महाकपिः। शुशुभे राक्षसेन्द्रस्य स्वपतः शयनोत्तमं गन्धहस्तिनि संविष्टे यथा प्रस्रवणं महत्। काञ्चनाङ्गदनद्धौ च ददर्श स महात्मनः विक्षिप्तौ राक्षसेन्द्रस्य भुजाविन्द्रध्वजोपमौ। ऐरावतविषाणाग्रैः आपीडनकृतव्रणौ वज्रोल्लिखितपीनांसौ विष्णुचक्रपरीक्षतौ। पीनौ समसुजातांसौ सङ्गतौ बलसंयुतौ सुलक्षणनखाङ्गुष्टौ स्वङ्गुलीतललक्षितौ। संहतौ परिघाकारौ वृत्तौ करिकरोपमौ विक्षिप्तौ शयने शुभ्रे पञ्चशीर्षा विवोरगौ। शशक्षकजकल्पेन सुशीतेन सुगन्धिना चन्दनेन परार्ध्येण स्वनुलिप्तौ स्वलङ्कृतौ। उत्तमस्त्रीविमृदितौ गन्धोत्तमनिषेवितौ यक्षपन्नगगन्धर्व देवदानवराविणौ। ददर्श स कपिस्तस्य बाहूशयनसंस्थितौ मन्दरस्यान्तरे सुप्तौ महाहीरुषिताविव। ताभ्यां स
परिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः शुशुभे चलसङ्काशः शृङ्गाभ्यामिव मन्दरः चूतपुन्नागसुरभिर्वकुलोत्तमसंयुतः मृष्टान्नरससंयुक्तः पानगन्धः पुरःसरः तस्य राक्षसराजस्य निश्चक्राममहामुखात् शयानस्य विनिश्वासः पूरयन्निव तद्गृहम् मुक्तामणिविचित्रेण काञ्चनेन विराजितं मुकुटेनापवृत्तेन कुण्डलोज्ज्वलिताननं रक्तचन्दनदिग्धेन तथा हारेण शोभिना पीनायतविशालेन वक्षसाभिविराजितं पाण्डरेणापविद्धेन क्षौमेण क्षतजेक्षणं महार्हेण सुसंवीतं पीतेनोत्तमवाससा माशराशिप्रतीकाशं निःश्वसन्तं भुजङ्गवत् गाङ्गे महतितो यान्ते प्रसुप्तमिव कुञ्जरं चतुर्भिः काञ्चनैर्दीपैः दीप्यमानचतुर्दिशं प्रकाशीकृतसर्वाङ्गं मेघं विद्युद्गणैरिव पादमूलगताश्चान्या ददर्श सुमहात्मनः पत्नी सप्रियभार्यस्य तस्य रक्षः पतेर्गृहे शशिप्रकाशवदनाः चारुकुण्डलभूषिताः अम्लानमाल्याभरणा ददर्श हरियूथपः नृत्तवादित्रकुशला राक्षसेन्द्रभुजाङ्कगाः वराभरणधारिण्यो निषण्णाददृशे हरिः वज्रवैडूर्यगर्भाणि श्रवणान्तेषु योषितां ददर्श तापनीयानि कुण्डलान्यङ्गदानि च तासां चन्द्रोपमैर्वक्त्रैः शुभैर्ललितकुण्डलैः विरराजविमानं तन्नभस्तारागणैरिव मदव्यायामखिन्नास्ता राक्षसेन्द्रस्य योषितः तेषु तेष्ववकाशेषु प्रसुप्तास्तनुमध्यमाः अङ्गहारैस्तथैवान्या कोमलैर्नृत्तशालिनी विन्यस्तशुभसर्वाङ्गी प्रसुप्ता वरवर्णिनी काचिद्वीणां परिष्वज्य प्रसुप्ता सम्प्रकाशते महानदी प्रकीर्णेव नलिनीपोतमाश्रिता अन्या कक्षगतेनैव मड्डुकेनासिते क्षणा प्रसुप्ता भामिनी भाति बालपुत्रेव वत्सला पटहं चारु सर्वाङ्गी पीड्यशेते शुभस्तनी चिरस्य रमणं लब्ध्वा परिष्वज्येव कामिनी काचिद्वंशं परिष्वज्य सुप्ता कमललोचना रहप्रियतमं लब्ध्वा सकाममिव कामिनी विपञ्चीं परिगृह्यान्या नियता नृत्यशालिनी निद्रावशमनुप्राप्ता सह कान्तेव भामिनी अन्या कनकसङ्काशैर्मृदुपीनैर्मनोरमैः मृदङ्गं परिपीड्याङ्गैः प्रसुप्ता मत्तलोचना भुजपार्श्वान्तरस्थेन कक्षगेन कृशोदरी पणवेन सहानिन्द्या सुप्ता मदकृतश्रमा डिण्डिमं परिगृह्यान्या तथैवासक्तडिण्डिमा प्रसुप्ता तरुणं वत्सम् उपगृह्येव भामिनी काचिदाडम्बरं नारी भुजसंभोगपीडितं
कृत्वा कमलपत्राक्षी प्रसुप्ता मदमोहिता कलशीमपविध्यान्या प्रसुप्ता भाति भामिनी वसन्ते पुष्पशबला मालेव परिमार्जिता पाणिभ्यां च कुचौ काचित् सुवर्णकलशोपमौ उपगुह्याबला सुप्ता निद्राबलपराजिता अन्या कमलपत्राक्षी पूर्णेन्दु सदृशानना अन्या मालिङ्ग्य शुश्रूणीं प्रसुप्ता मदविह्वला आतोद्यानि विचित्राणि परिष्वज्या परा स्त्रियः निपीड्य च कुचैः सुप्ताः कामिन्यः कामुकानिव तासामेकान्तविन्यस्ते शयानां शयने शुभे ददर्शरूपसम्पन्नाम् अपरां स कपिस्त्रियं मुक्तामणिसमायुक्तैः भूषणैः सुविभूषितां विभूषयन्तीम् इव च स्वश्रिया भवनोत्तमम् गौरीं कनकवर्णाङ्गीम् इष्टामन्तःपुरेश्वरीं कपिर्मन्दोदरीं तत्र शयानां चारुरूपिणीं सतां दृष्ट्वा महाबाहुः भूषितां मारुतात्मजः तर्कयामास सीतेति रूपयौवनसम्पदा हर्षेण महता युक्तो ननन्दहरियूथपः आस्फोटयामास चुचुम्बपुच्छं ननन्दचिक्रीडजगौ जगाम स्तम्भानरोहन्निपपात भूमौ निदर्शयन् स्वां प्रकृतिं कपीनाम् इति श्रीमद् रामायणे सुन्दरकाण्डे 10 सर्गाः।